श्री हनुमान कवचम वामे करे गदां धार्यां दक्षिणे चाभयं दधात् रामनामाङ्कितं वक्षे बजरंगं नमाम्यहम् अञ्जनीगर्भसम्भूतं वायुपुत्रं महाबलं सर्वसङ्कटहर्तारं बजरंगं विचिन्तयेत् मस्तके पातु मां वीरो ललाटे भीमनायक नेत्रयोः पातु मां नित्यं रामदूतः प्रतापवान् कर्णौ पातु महाशूरो नासिके पातु पावन मुखे वाग्देह संयुक्तो हनुमान् मे सदावतु हृदये पातु मां राम भक्तिशक्तिप्रदायक उरस्थले महावीरः सर्वभीतिनिवारण बाहु मे पातु तेजस्वी करौ कर्मसुधारक शत्रुच्छेदनकालेषु हनुमान् मे सहायक कट्यां पातु महायोगी जङ्घयोः पातु वेगवान् पादयोः पातु मां नित्यं लङ्कादाहकवीर्यवान् दिशो दश च रक्षन्तु कालत्रयविरोधिनः अदृश्यभयदोषेभ्यो हनुमान् मां विमोचयेत् गृहे रणे च यात्रायां रोगे शत्रुविघातके सर्वत्र पातु मां नित्यं बजरङ्गबलान्विता एतत्कवचमादृत्य यो नित्यं मनसा स्मरेत् तस्य साहसमास्थाय हनुमान् पथि वर्तते वामे करे गदां धार्यां दक्षिणे चाभयं दधात् रामनामाङ्कितं वक्षे बजरंगं नमाम्यहम् अञ्जनीगर्भसम्भूतं वायुपुत्रं महाबलं सर्वसङ्कटहर्तारं बजरंगं विचिन्तयेत् मस्तके पातु मां वीरो ललाटे भीमनायक नेत्रयोः पातु मां नित्यं रामदूतः प्रतापवान् कर्णौ पातु महाशूरो नासिके पातु पावन मुखे वाग्देह संयुक्तो हनुमान् मे सदावतु हृदये पातु मां राम भक्तिशक्तिप्रदायक उरस्थले महावीरः सर्वभीतिनिवारण बाहु मे पातु तेजस्वी करौ कर्मसुधारक शत्रुच्छेदनकालेषु हनुमान् मे सहायक कट्यां पातु महायोगी जङ्घयोः पातु वेगवान् पादयोः पातु मां नित्यं लङ्कादाहकवीर्यवान् दिशो दश च रक्षन्तु कालत्रयविरोधिनः अदृश्यभयदोषेभ्यो हनुमान् मां विमोचयेत् गृहे रणे च यात्रायां रोगे शत्रुविघातके सर्वत्र पातु मां नित्यं बजरङ्गबलान्विता एतत्कवचमादृत्य यो नित्यं मनसा स्मरेत् तस्य साहसमास्थाय हनुमान् पथि वर्तते वामे करे गदां धार्यां दक्षिणे चाभयं दधात् रामनामाङ्कितं वक्षे बजरंगं नमाम्यहम् अञ्जनीगर्भसम्भूतं वायुपुत्रं महाबलं सर्वसङ्कटहर्तारं बजरंगं विचिन्तयेत् मस्तके पातु मां वीरो ललाटे भीमनायक नेत्रयोः पातु मां नित्यं रामदूतः प्रतापवान्
कर्णौ पातु महाशूरो नासिके पातु पावना मुखे वाग्देह संयुक्तो हनुमान् मे सदावतु हृदये पातु मां राम भक्तिशक्तिप्रदायक उरस्थले महावीरः सर्वभीतिनिवारण बाहु मे पातु तेजस्वी करौ कर्मसुधारक शत्रुच्छेदनकालेषु हनुमान् मे सहायक कट्यां पातु महायोगी जङ्घयोः पातु वेगवान् पादयोः पातु मां नित्यं लङ्कादाहकवीर्यवान् दिशो दश च रक्षन्तु कालत्रयविरोधिनः अदृश्यभयदोषेभ्यो हनुमान् मां विमोचयेत् गृहे रणे च यात्रायां रोगे शत्रुविघातके सर्वत्र पातु मां नित्यं बजरङ्गबलान्विता एतत्कवचमादृत्य यो नित्यं मनसा स्मरेत् तस्य साहसमास्थाय हनुमान् पथि वर्तते वामे करे गदां धार्यां दक्षिणे चाभयं दधात् रामनामाङ्कितं वक्षे बजरङ्गं नमाम्यहम् अञ्जनीगर्भसम्भूतं वायुपुत्रं महाबलं सर्वसङ्कटहर्तारं बजरङ्गं विचिन्तयेत् मस्तके पातु मां वीरो ललाटे भीमनायक नेत्रयोः पातु मां नित्यं रामदूतः प्रतापवान् कर्णौ पातु महाशूरो नासिके पातु पावना मुखे वाग्देह संयुक्तो हनुमान् मे सदावतु हृदये पातु मां राम भक्तिशक्तिप्रदायक उरस्थले महावीरः सर्वभीतिनिवारण बाहु मे पातु तेजस्वी करौ कर्मसुधारक शत्रुच्छेदनकालेषु हनुमान् मे सहायक कट्यां पातु महायोगी जङ्घयोः पातु वेगवान् पादयोः पातु मां नित्यं लङ्कादाहकवीर्यवान् दिशो दश च रक्षन्तु कालत्रयविरोधिनः अदृश्यभयदोषेभ्यो हनुमान् मां विमोचयेत् गृहे रणे च यात्रायां रोगे शत्रुविघातके सर्वत्र पातु मां नित्यं बजरङ्गबलान्विता एतत्कवचमादृत्य यो नित्यं मनसा स्मरेत् तस्य साहसमास्थाय हनुमान् पथि वर्तते वामे करे गदां धार्यां दक्षिणे चाभयं दधात् रामनामाङ्कितं वक्षे बजरङ्गं नमाम्यहम् अञ्जनीगर्भसम्भूतं वायुपुत्रं महाबलं सर्वसङ्कटहर्तारं बजरङ्गं विचिन्तयेत् मस्तके पातु मां वीरो ललाटे भीमनायक नेत्रयोः पातु मां नित्यं रामदूतः प्रतापवान् कर्णौ पातु महाशूरो नासिके पातु पावना मुखे वाग्देह संयुक्तो हनुमान् मे सदावतु हृदये पातु मां राम भक्तिशक्तिप्रदायक उरस्थले महावीरः सर्वभीतिनिवारण बाहु मे पातु तेजस्वी करौ कर्मसुधारक शत्रुच्छेदनकालेषु हनुमान् मे सहायक कट्यां पातु महायोगी
जङ्घयोः पातु वेगवान् पादयोः पातु मां नित्यं लङ्कादाहकवीर्यवान् दिशो दश च रक्षन्तु कालत्रयविरोधिनः अदृश्यभयदोषेभ्यो हनुमान् मां विमोचयेत् गृहे रणे च यात्रायां रोगे शत्रुविघातके सर्वत्र पातु मां नित्यं बजरङ्गबलान्विता एतत्कवचमादृत्य यो नित्यं मनसा स्मरेत् तस्य साहसमास्थाय हनुमान् पथि वर्तते वामे करे गदां धार्यां दक्षिणे चाभयं दधात् रामनामाङ्कितं वक्षे बजरङ्गं नमाम्यहम् अञ्जनीगर्भसम्भूतं वायुपुत्रं महाबलं सर्वसङ्कटहर्तारं बजरङ्गं विचिन्तयेत् मस्तके पातु मां वीरो ललाटे भीमनायक नेत्रयोः पातु मां नित्यं रामदूतः प्रतापवान् कर्णौ पातु महाशूरो नासिके पातु पावना मुखे वाग्देहसंयुक्तो हनुमान् मे सदावतु हृदये पातु मां राम भक्तिशक्तिप्रदायक उरस्थले महावीरः सर्वभीतिनिवारण बाहु मे पातु तेजस्वी करौ कर्मसुधारक शत्रुच्छेदनकालेषु हनुमान् मे सहायक कटियां पातु महायोगी जङ्घयोः पातु वेगवान् पादयोः पातु मां नित्यं लङ्कादाहकवीर्यवान् दिशो दश च रक्षन्तु कालत्रयविरोधिनः अदृश्यभयदोषेभ्यो हनुमान् मां विमोचयेत् गृहे रणे च यात्रायां रोगे शत्रुविघातके सर्वत्र पातु मां नित्यं बजरङ्गबलान्विता एतत्कवचमादृत्य यो नित्यं मनसा स्मरेत् तस्य साहसमास्थाय हनुमान् पथि वर्तते वामे करे गदां धार्यां दक्षिणे चाभयं दधात् रामनामाङ्कितं वक्षे बजरङ्गं नमाम्यहम् अञ्जनीगर्भसम्भूतं वायुपुत्रं महाबलं सर्वसङ्कटहर्तारं बजरङ्गं विचिन्तयेत् मस्तके पातु मां वीरो ललाटे भीमनायक नेत्रयोः पातु मां नित्यं रामदूतः प्रतापवान् कर्णौ पातु महाशूरो नासिके पातु पावना मुखे वाग्देहसंयुक्तो हनुमान् मे सदावतु हृदये पातु मां राम भक्तिशक्तिप्रदायक उरस्थले महावीरः सर्वभीतिनिवारण बाहु मे पातु तेजस्वी करौ कर्मसुधारक शत्रुच्छेदनकालेषु हनुमान् मे सहायक कटियां पातु महायोगी जङ्घयोः पातु वेगवान् पादयोः पातु मां नित्यं लङ्कादाहकवीर्यवान् दिशो दश च रक्षन्तु कालत्रयविरोधिनः अदृश्यभयदोषेभ्यो हनुमान् मां विमोचयेत् गृहे रणे च यात्रायां रोगे शत्रुविघातके सर्वत्र पातु मां नित्यं बजरङ्गबलान्विता एतत्कवचमादृत्य यो नित्यं मनसा स्मरेत्
तस्य साहसमास्थाय हनुमान् पथि वर्तते। वामे करे गदां धार्यां दक्षिणे चाभयं दधात्। रामनामाङ्कितं वक्षे बजरङ्गं नमाम्यहम्। अञ्जनीगर्भसम्भूतं वायुपुत्रं महाबलं सर्वसङ्कटहर्तारं बजरङ्गं विचिन्तयेत्। मस्तके पातु मां वीरो ललाटे भीमनायक। नेत्रयोः पातु मां नित्यं रामदूतः प्रतापवान्। कर्णौ पातु महाशूरो नासिके पातु पावन। मुखे वाग्देह संयुक्तो हनुमान् मे सदावतु। हृदये पातु मां राम भक्तिशक्तिप्रदायक। उरस्थले महावीरः सर्वभीतिनिवारण। बाहु मे पातु तेजस्वी करौ कर्मसुधारक। शत्रुच्छेदनकालेषु हनुमान् मे सहायक। कटियां पातु महायोगी जङ्घयोः पातु वेगवान्। पादयोः पातु मां नित्यं लङ्कादाहकवीर्यवान्। दिशो दश च रक्षन्तु कालत्रयविरोधिनः। अदृश्यभयदोषेभ्यो हनुमान् मां विमोचयेत्। गृहे रणे च यात्रायां रोगे शत्रुविघातके। सर्वत्र पातु मां नित्यं बजरङ्गबलान्विता। एतत्कवचमादृत्य यो नित्यं मनसा स्मरेत् तस्य साहसमास्थाय हनुमान् पथि वर्तते। वामे करे गदां धार्यां दक्षिणे चाभयं दधात्। रामनामाङ्कितं वक्षे बजरङ्गं नमाम्यहम्। अञ्जनीगर्भसम्भूतं वायुपुत्रं महाबलं सर्वसङ्कटहर्तारं बजरङ्गं विचिन्तयेत्। मस्तके पातु मां वीरो ललाटे भीमनायक। नेत्रयोः पातु मां नित्यं रामदूतः प्रतापवान्। कर्णौ पातु महाशूरो नासिके पातु पावन। मुखे वाग्देह संयुक्तो हनुमान् मे सदावतु। हृदये पातु मां राम भक्तिशक्तिप्रदायक। उरस्थले महावीरः सर्वभीतिनिवारण। बाहु मे पातु तेजस्वी करौ कर्मसुधारक। शत्रुच्छेदनकालेषु हनुमान् मे सहायक। कटियां पातु महायोगी जङ्घयोः पातु वेगवान्। पादयोः पातु मां नित्यं लङ्कादाहकवीर्यवान्। दिशो दश च रक्षन्तु कालत्रयविरोधिनः। अदृश्यभयदोषेभ्यो हनुमान् मां विमोचयेत्। गृहे रणे च यात्रायां रोगे शत्रुविघातके। सर्वत्र पातु मां नित्यं बजरङ्गबलान्विता। एतत्कवचमादृत्य यो नित्यं मनसा स्मरेत् तस्य साहसमास्थाय हनुमान् पथि वर्तते। वामे करे गदां धार्यां दक्षिणे चाभयं दधात्। रामनामाङ्कितं वक्षे बजरङ्गं नमाम्यहम्। अञ्जनीगर्भसम्भूतं वायुपुत्रं महाबलं सर्वसङ्कटहर्तारं बजरङ्गं विचिन्तयेत्। मस्तके पातु मां वीरो ललाटे भीमनायक। नेत्रयोः पातु मां नित्यं
रामदूतः प्रतापवान् कर्णौ पातु महाशूरो नासिके पातु पावना मुखे वाग्देह संयुक्तो हनुमान् मे सदावतु हृदये पातु मां राम भक्तिशक्तिप्रदायक उरस्थले महावीरः सर्वभीतिनिवारण बाहु मे पातु तेजस्वी करौ कर्मसुधारक शत्रुच्छेदनकालेषु हनुमान् मे सहायक कटियां पातु महायोगी जङ्घयोः पातु वेगवान् पादयोः पातु मां नित्यं लङ्कादाहकवीर्यवान् दिशो दश च रक्षन्तु कालत्रयविरोधिनः अदृश्यभयदोषेभ्यो हनुमान् मां विमोचयेत् गृहे रणे च यात्रायां रोगे शत्रुविघातके सर्वत्र पातु मां नित्यं बजरङ्गबलान्विता एतत्कवचमादृत्य यो नित्यं मनसा स्मरेत् तस्य साहसमास्थाय हनुमान् पथि वर्तते वामे करे गदां धार्यां दक्षिणे चाभयं दधात् रामनामाङ्कितं वक्षे बजरङ्गं नमाम्यहम् अञ्जनीगर्भसम्भूतं वायुपुत्रं महाबलं सर्वसङ्कटहर्तारं बजरङ्गं विचिन्तयेत् मस्तके पातु मां वीरो ललाटे भीमनायक नेत्रयोः पातु मां नित्यं रामदूतः प्रतापवान् कर्णौ पातु महाशूरो नासिके पातु पावना मुखे वाग्देह संयुक्तो हनुमान् मे सदावतु हृदये पातु मां राम भक्तिशक्तिप्रदायक उरस्थले महावीरः सर्वभीतिनिवारण बाहु मे पातु तेजस्वी करौ कर्मसुधारक शत्रुच्छेदनकालेषु हनुमान् मे सहायक कटियां पातु महायोगी जङ्घयोः पातु वेगवान् पादयोः पातु मां नित्यं लङ्कादाहकवीर्यवान् दिशो दश च रक्षन्तु कालत्रयविरोधिनः अदृश्यभयदोषेभ्यो हनुमान् मां विमोचयेत् गृहे रणे च यात्रायां रोगे शत्रुविघातके सर्वत्र पातु मां नित्यं बजरङ्गबलान्विता एतत्कवचमादृत्य यो नित्यं मनसा स्मरेत् तस्य साहसमास्थाय हनुमान् पथि वर्तते श्रीहनुमान् कवचं श्रीहनुमतार्पणमस्तु।